दशमस्कन्धः अथ 350तमोऽध्यायः 53rd chapter रागं नाटै। श्रीशुक उवाच वैदर्भ्यासतु सन्देशं निशम्य यदुनन्दनः प्रगृह्य पाणिनः पाणिं प्रहसन्निदमब्रवीत्। श्रीभगवानुवाच तथाहमपि तच्चित्तो निद्रां च न लभे ऋषि वेदाहं रुक्मिणा द्वेषात् ममोद्बाहो निवारितः तावानयिष्य उन्मत्य राजन्यापसतान् हृदे मत्परामनवद्याङ्गे मेधसोऽग्निशिखामिव। श्रीशुकोवाच उद्वाहर्षं च विज्ञाय रुक्मिण्या मधुसूदनः रथः संयुज्यतामाशु दारुकेत्याह सारथिम् सचाश्वैः शैव्य सुग्रीव मेघपुष्पबलाहकैः युक्तं रथमुपानीय तस्थो प्राञ्जलिरग्रतः आरुह्य स्यन्दनं शौरिः द्विजमारोप्य दुर्नगैः आनर्तात् एकरात्रेण विदर्भानगमद्दयैः राजा सकुण्डिनपतिः पुत्रस्येह वशं गतः शिशुपालाय स्वां कन्यां दास्यन् कर्माण्यकारयत् पुरं सम्मृष्ट संसिक्त मार्गरत्या चतुष्पदम् चित्रद्विजपदाकाभिः तोरणैः समलङ्कृतम् सगन्धमाल्याभरणैः विरजोम्बरभूषितैः जुष्टं स्त्रीपुरुषैः श्रीमत् गृहैः अगुरुदूपितैः पित्रे विप्राश्च विधिवन्नृप बोधयित्वा यथा न्यायम् वाचयामास मङ्गलम् सुस्नातां सुदतीं कन्यां कृतकौतुकमङ्गला अहं ताशुकम् उग्मेन भूषिता भूषणोत्तमैः चक्रुस्सा वर्ग्यजुर्मन्त्रैः वद्वा रक्षां द्विजोत्तमाः पुरोहितो अथर्वविदेवै जुहाव ग्रहशान्तये विरूपी अप्यवान् विरूप्यरूपी अवासांसि तिलांश्च गुणमिश्रितान् प्रादाधेनुश्च विप्रेभ्यो राजा विधिविदाम्बरः एवं चेदिपति राजा दमघोषसुताय वै कारयामास मन्त्रज्ञे सर्वम् अभ्युदयोचितम् अच्युद्भिः गजानीकैः स्यन्दनैर्हेममालिभिः पत्यश्वसङ्कुलैः सैन्यैः परीतः कुण्डिनं ययो तं वै विदर्भाधिपतिः सम् अभ्येत्य अभिपूज्य च निवेशयामास मुदा कल्पितान्यनिवेशने तत्र शाल्वो जरासन्धो दन्तवक्त्रो विदूरसः आजग्मुश्च चैत्यपक्षीयाः पौण्ड्रकाद्याः सहस्रशः कृष्णनामद्विषो यत्ताः कन्यां चैद्याय साधितुम् यद्यागत्य हरे कृष्णो रामाद्यैर्यदुभिर्वृतः योऽस्यामः संहतास्तेन इति निश्चितमानसाः आजग्मुर्भूभुजः सर्वे समग्रबलावाहनाः श्रुत्वेतद् भगवान् रामः विपक्षी नृपोद्यमम् कृष्णं चैकं गतं मर्तुं कन्यां कलहशङ्कितः बलेन महता सार्धं भ्रातृस्नेहपरिप्लुतः त्वरितः कुण्डिनं प्रागाद्यशाश्वरतपत्तिभिः भीष्मकन्यावरारोहाः काङ्क्षन्ति आगमनं वरेः प्रत्यावत्तिम् अपश्यन्ति द्विजस्य अचिन्तयत्तदा अहो त्रियामान्तरित उद्बाहो मेल्परादसः नागच्छति अरविन्दाक्षो नाहं वेद्यत्र कारणम् सोऽपि न वर्तते यद्यापि मत्सन्देशहरो द्विजः अपि मय्यनवद्यात्मा दृष्ट्वा किञ्चित् जुगुप्सितं मत्पाणिग्रहणे नूनं न आयाति हि कृतोद्यमः दुर्भगायानमे दाता नानुकूलो महेश्वरः देवी वा विमुखा गौरी रुद्राणि गिरिजा सती एवं चिन्तयति बाला गोविन्दहृतमानसा न्यमीलयत कालज्ञानेत्रे च अश्रुकलाकुले एवं वद्वा प्रतीक्षन्त्या गोविन्दागमनं नृप वामऊर्भुजो नेत्रम् अस्फुरन् प्रियभाषिणः तकृष्टविनिर्दिष्टः स एव द्विजसत्तमः अन्तः पुरसरीं देवीं राजपुत्रीं ददर्शः सा तं प्रहृष्टवदनम् अव्यग्रात्मगतिं सती आलक्ष्य लक्षणाभिज्ञा सम् अपृच्छत् शुचिस्मिता तस्या आवेदयत् प्राप्तं शशंस यदुनन्दनं मुक्तं च सत्यवचनम् आत्मोपनयनं प्रति तम् आगतं समाज्ञाय वैदर्भी हृष्टमानसा न पश्यन्ति ब्राह्मणाय
प्रियं मन्यन्न नाम सा प्राप्तो श्रुत्वा स्वदुहितुः उद्वाहः प्रेक्षणोत्सुको अभ्ययातूर्णघोषेण रामकृष्णो समर्हणे मधुपर्कम् उपानीय वासांसि विरजांसि सः उपायनानि भीष्टानि विधिवत् समपूजयत् तयोर्निवेशनं श्रीमद् उपकल्प्य महामतिः सैन्ययो सानुगयोगो आदित्यं विददे यदा एवं राज्ञां समेतानां यथा वीर्यं यथा वयः यथा बलं यथा वित्तं सर्वैः कामैः समर्हयत् कृष्णमागतमाकर्ण्य विदर्भपुरवासिनः आगत्य नेत्राञ्जलिभिः बभुः तन्मुखपङ्कजम् अस्यैव भार्या भवितुं रुक्मिणी अर्हति न परा असौ अप्यनवध्यात्मा वैष्म्या समुचितः पतिः किञ्चित् सुचरितं यन्नः तेन तुष्टस्त्रिलोककृत अनुगृह्णातु गृह्णातुं वैदर्भ्या पाणिमच्युतः एवं प्रेमकलाबद्धा वदन्ति स्पपुरूकसः कन्या चान्तः पुरात् प्रागात् भटैर्गुप्ताम्बिकालयम् पद्भ्यामि निर्ययो द्रष्टुं भवान्या पादपल्लवम् यास अनुध्यायतो संयङ्ग मुकुन्द चरणाम्बुजम् यदवा मातृभिः सार्धं सखीभिः परिवारिता गुप्ता राजभटे शूरैः सन्नद्धैः उद्यतायुधैः मृदङ्गशङ्खपणवाः तुल्यभैर्यश्च दग्निने नानोपहारबलिभिः वारुमुख्याः सहस्रशः सद्गन्धवस्त्राभरणैः द्विजपत्यः स्वलङ्कृताः गायन्तश्च स्तुवन्तश्च गायका वाद्यवादकाः परिवार्यवधूं जग्मुः सुतमागतवन्दिनः आसाद्य देवसिदनं देवी सदनं दौतपादकराम्बुजा उपस्पृश्य शुचिः शान्ता प्रविवेश अम्बिकान्तिकं ता वै प्रवेशो बाला विधिज्ञा विप्रयोजितः भवानी वन्दया चक्रुः भवपत्नी भवान्विता नमस्ये तु अम्बिके भीक्ष्णं स्वसन्तानयुतां शिवाम् भूयात् पतिर्मे भगवान् कृष्णस्तत् अनुमोदताम् अद्भिः गन्धाक्षतैः धूपैः वासस्रङ्माल्यभूषणैः नानोपहारबलिभिः प्रदीपावलिभिः पृथक् विप्रस्त्रियः पतिमतीः तथा तैः समपूजयत् लवणापूपताम्बूल कण्ठसूत्रफलेक्षुभिः तस्यै स्त्रियस्ता प्रददुः शेषां युजुराशिषः ताभ्यो देवे नमश्चक्रे शेषां च जगृगे वधूः मुनिव्रतमत त्यक्त्वा निश्चक्रामाम्बिका गृहात् प्रगृह्य पाणिना भृत्यां रत्नमुद्रोपशोभिना तां देवमायामिव वीरमोहिनीं सुमध्यमां कुण्डलमण्डिताननां श्यामार्पितरत्नमेखलां व्यञ्जस्तनीं कुन्तलशङ्कितेक्षणा शुचिस्मितां बिम्बबलादरद्युतिः शोणायमां द्विजकुन्दकुड्बलां पदाचलन्ति कलहं जगामि सिञ्जत्कलानूपुरधाम शोभिना विलोक्य वीरा मुहुः समागता यशस्विनः तत्कृतहृच्छयार्दिताः यां वीक्ष्यते नृपतयः तदुदारः स व्रीडावलोकहृतचेतस उज्जितास्त्राः पेतुक्षितो गजरताश्वगदा विमूढा यान्त्राचलेन हरयर्पयति शुशोभाम् सैवं शनैः चलयति चलपद्मकोशौ प्राप्तिं तदा भगवतः प्रसमीक्षमाना उत्सार्य वामकरजैः अलकानपाङ्गैः प्राप्तां कैशतनृपान् ददृशे अच्युतं सा कामराजकन्यार्धमाक्षितीं कृष्णो द्विषदां समीक्षतां तदं समारूप्य सुपर्णलक्षणं राजचक्रं परिभूय माधवः ततो ययो रामपुरोगमैः शनैः शृगालमध्यादिव भागहृद्हरिः तम्मानिन स्वाभिभवं यशक्षयं परे जरासन्दवशानसे गिरे अहोदिगस्मान् यश आतदन्वना गोपैः हृतं केसरिना मृगैरिव श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिणीहरणं नाम 53तमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।